बृहस्पतिर्दधातु बृहदस्वामरुतः पृथ्वीमातरः शुभं जावनो विदधे भुजग्मया अग्निजुहामनवः शूरचक्षसो विश्वेनो देवा अवसागमन्य भद्रं कर्णेभिः शृणुयाम देवा स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिर्व्यसेमहि देवहितं जदायु शतमिन्नु शरदो अन्ति देवा जत्राणशक्राजरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्तो आदित्यद्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं तं पत्नीभिरनुदक्षेम देवाः पुत्रैर्भ्रातृभिरुत्तवा हिरण्यैनाकं गृह्णानाः शुक्लस्य लोके तृतीये पृष्ठे अधिरोचने दिवा द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ यतो यतः समीहसे ततो नो अवयं कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ सहना भवतु ॐ सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।